नवग्रहकवचं ब्रह्मोवाच। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात्। दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात्। दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु। योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात्। दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात्। दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात्। दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात् दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात् दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात् दारार्थी लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात् दारार्थी लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात्। दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं रघुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधी। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमापुनीयात्। दारार्थी लभते भार्यां स्वरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकबन्ध्या जन्मबन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। ग्रहयामले उत्तरखण्डे नवग्रहकवचं सम्पूर्णम्।